नमस्काराः सुहृदः। यः दध धातोः रूप निरूपण प्रसंगे लट लकारे रूपाणि उक्तानि, लिटि लकारे प्रक्रियायां तत्र कश्चन विशेषः अस्ति। यतो हि लिटि अत्र एत्वाभ्यासलोपौ भवतः। तत्र एत्वाभ्यासलोप विधायके द्वे सूत्रे व्याख्याते। अतः एक हल मध्ये नादेशादेर लिटि इति एकं सूत्रं, द्वितीयं च थलि च सेटि इति। सूत्रयोः अर्थः विवृतः। मन्ये सः अर्थः भवद्भिः सर्वैरपि श्रोतृभिः सम्यक्तया अवगतः स्यात्। अर्थः अवगतो न वा? यदि अर्थावगतौ कश्चन संशयः अस्ति तर्हि वक्तव्यं, तस्य यथामति निवारणं कर्तुं प्रयतिष्यते। किं कश्चन संशयस्तु नास्ति। तर्हि अग्रे या पंक्तिरस्ति सा पंक्तिः इदानीं स्पष्टीकरणीया। ग्रन्थे पंक्तिरियमस्ति, आदेशश्चेह वैरूप्य संपादक एवाश्रीयते शशिदद्योः प्रतिषेध वचनास् ज्ञापकात् तेन प्रकृतिजश्चरान् तेषु षत्स्वपि एत्वाभ्यास लोपौ स्त एव। अस्याः पंक्तयेः आशयः इत्थमस्ति। अतः एक हल मध्ये नादेशादेर लिटि इति सूत्र व्याख्यायाम् उक्तं ल्यण् निमित्तादेशादिकं न भवति यदङ्गम्। लिटं लकारं निमित्तीकृत्य यस्य अंगस्य आदेशादिकं न भवति। अत्र आदेश शब्देन कीदृशः आदेशो ग्राह्यः? सर्वोपि आदेशो न ग्राह्यः। तर्हि येन आदेशेन कृतेन रूपे प्रयोगे किंचित् वैरूप्यम् आगच्छति, तादृशः एव आदेशः अत्र ग्राह्यः। यथा अभ्यासे चर्च इति सूत्रेण अभ्यासे जस्त्वम् अपि भवति चर्त्वम् अपि भवति। तत्र झषां जषः खयां चरः इति व्यवस्था अस्ति। झषः सन्ति झ भ घ ढ ध ज ब ग ड द एते वर्णाः। एतेषां वर्णानां स्थाने जषादेशो भवति। झकारस्य जश् जकारः, भकारस्य जश् बकारः, घकारस्य गकारः, ढकारस्य ढकारः, धकारस्य धकारः। एतेषु आदेशेषु वैरूप्यम् आगच्छति। झकारस्य स्थाने जकारः भवति, रूप भेदो भवति। किन्तु यत्र स्थानिनः सन्ति ज ब ग ड द तत्रापि तु जस्त्वं भवति। ज ब ग ड द एतेषां स्थानिनां स्थाने जशादेशः कः भवति? स एव भवति। जकारस्य जकार एव, गकारस्य गकार एव। तत्र रूपे किमपि वैचित्र्यं नागच्छति, रूप भेदो न भवति। आदेशे कृतेपि वैरूप्यं नागच्छति। तादृशः यः आदेशः यस्मिन् आदेशे कृते रूप भेदो न भवति, तादृशः आदेशः अत्र न ग्राह्यः। अर्थात
यस्मिन् आदेशे रूप भेदो न भवति तादृशे आदेशे सति अपि इदं सूत्रम हेत्वाभ्यास लोप विधायकम सूत्रम प्रवर्तते एव। अवगम्यते? हेत्वाभ्यास लोप विधायकम सूत्रम कुत्र न प्रवर्तते यत्र आदेशे सति रूप भेदो भवति तत्र न प्रवर्तते, यत्र आदेशे जातेपि रूप भेदो न भवति तत्र तु इदं हेत्वाभ्यास लोप विधायकम सूत्रम प्रवर्तते एव। इदानीं प्रश्नो भवति यत् एतादृश्यां व्याख्यायां प्रमाणं किम् अस्ति? विना प्रमाणमेव उच्यते किम्? अथवा किमपि प्रमाणमपि अस्ति? तत्र उक्तम् अस्ति प्रमाणं, सूत्रकार वचनं प्रमाणं। किं तत् सूत्रकार वचनं? तो भगवान सूत्रकारः अग्रे ब्रवीति सूत्रयति न शस दद वादि गुणानाम्। अनेन सूत्रेण किं क्रियते? शश धातोः दद धातोः वादीनां धातूनां किंच यस्य धातोः असंयुक्त हल मध्यस्थ अकारः गुणशब्देन भावितः तस्य धातोः हेत्वाभ्यास लोप निषेधो विधीयते। ज्ञातम्? यदि अतः एक हल मध्ये इति सूत्रे आदेश शब्देन यह कोपि सर्वोपि आदेशः गृह्येत तदा शश धातौ अभ्यासे शकारस्य चर्त्वेन शकारः भवति, दद धातौ अभ्यासे दकारस्य जस्त्वेन दकारादेशो भवति। अतः यत्र आदेशः भवति तत्र तु हेत्वाभ्यास लोपो न भवति। अतः शश धातोः दद धातोः अभ्यास लोपः हेत्वं च प्राप्त एव न भविष्यति। तस्मात् कारणात् यतो हि तत्र आदेशः भवति। यदा प्राप्तिरेव नास्ति तर्हि तत्र निषेधः किमर्थं कृतः? न शश दद वादि गुणानाम् इति सूत्रेण तु शश धातोः दद धातोः हेत्वाभ्यास लोपस्य निषेधः क्रियते। स निषेधस्तु व्यर्थः संजातः यतो हि तत्र आदेश कारणात् प्राप्तिरेव नास्ति। अतः स निषेधः व्यर्थः सन् बोधयति ज्ञापयति यत् अत्र आदेश शब्देन स एव आदेशः ग्राह्यः येन आदेशेन वैरूप्यम् आगच्छति। यस्मिन् आदेशे वैरूप्यं न भवति स आदेशः अत्र न ग्राह्यः। तादृशे आदेशे कृतेपि हेत्वाभ्यास लोपौ भवतः एव। पंक्तेः अर्थः स्पष्टः संजातः। आदेशस्य इह वैरूप्य संपादकः। इह अर्थात अतः एक हल मध्ये आदेशादेर लिटि इति सूत्रे तथैव थलि च सेटि इति सूत्रेपि वैरूप्य संपादकः यः आदेशः स आदेशः एव गृह्यते। तादृशे आदेशे सत्येव सूत्रस्य हेत्वाभ्यास लोपस्य अप्रवृत्तिर्भवति। तत्र प्रमाणं शशि दद्योः प्रतिषेध वचनात् ज्ञापकात्। तत्र ज्ञापकम् अस्ति, प्रमाणम् अस्ति न शश दद वादि गुणानाम् इति सूत्रेण शशि दद्योः हेत्वाभ्यास लोप निषेधः। तेन तस्मात् कारणात् प्रकृति जश्चरां तेषु सत्स्वपि। यत्र प्रकृत्या स्थानी जश वर्तते तत्र जशः स्थाने जशादेशे सत्यपि रूपभेदो न भवति। एवमेव प्रकृत्या यत्र स्थानी चर वर्तते तत्र चर्त्वे कृतेपि रूपभेदो न भवति। तादृश स्थले हेत्वाभ्यास लोपौ स्तः भवतः एव। इदानीम् अनयोः सूत्रयोः अर्थ निरूपणानन्तरं दध धातोः लिटि लकारस्य
प्रक्रिया पूर्वकम रूपाणि वक्तव्यानि प्रथमं संक्षेपतः प्रक्रिया वक्तव्या अन्या प्रक्रिया समानैव वर्तते एत्वाभ्यास लोपः अत्र विशेषः अस्ति। ददधातोः परोक्षानद्यतन भूतार्थ वृत्तेः कर्तरि अर्थे परोक्ष लिट इति सूत्रेण लिटि लकारे लिटः स्थाने धातोः अनुदात्तत्वात् आत्मने पद संज्ञके प्रथम पुरुषैक वचने तादेशे तस्य स्थाने लिटस्तजयोरेशिरेच इति सूत्रेण एष इत्यादेशे षित्वात् सर्वादेशे तर्हि दध ए इति रूपं जातं धातोः लिटि धातोरनभ्यासस्य एकाचो द्वे प्रथमस्य इति सूत्राभ्यां द्वित्वे दध दध ए पूर्वस्य दध इत्यस्य अभ्यास संज्ञायाम् अभ्यासे हलादि शेषः इति हलादि शेषेण धकार लोपे द दध ए इत्यस्याम् अवस्थायाम् इदं सूत्रं प्रवर्तते। अतः एक हल मध्ये नादेशादिर् लिटि इति। अत्रापि अभ्यासे यः दकारः तस्य दकारस्य अभ्यासे चर्च इति सूत्रेण जस्त्वेन दकार एव भवति। तत्र आदेशस्तु अस्ति परन्तु सः आदेशः वैरूप्य संपादकः नास्ति अतः सूत्रम् इदम् अत्र प्रवर्तते। सूत्रं संगमयतु अत्र सूत्रार्थः वर्तते लृण् निमित्तादेशादिकं न भवति यदंगम अंगम किमस्ति द दध इति ए इति प्रत्यये परे पूर्वं यदस्ति द दध तदस्ति अंगम। अत्र यद्यपि आदेशः अस्ति अभ्यासे जस्त्वं तथापि सः आदेशः वैरूप्य संपादको नास्ति अतः लृनिमित्तादेशादिकं वैरूप्य संपादकादेशादिकं न भवति यदंगम तदंगम अस्ति द दध तदवयवस्य द दध इति यत् अंगम तस्य अंगस्य अवयवः यः अकारः कीदृशः अकारः असंयुक्त हल मध्यस्थः अकारः असंयुक्तौ हलौ स्तः कौ पूर्ववर्ती धकारः परवर्ती धकारः धकार धकारयोः असंयुक्तयोः हलोः मध्ये वर्तते अकारः तस्य अकारस्य एकारादेशो भवति। दध इत्यत्र यः अकारः तस्य अकारस्य एकारादेशः एकारादेशे कृते किं रूपं जातं दध इत्यस्य देध इति रूपं जातं। किंच अभ्यासः यः द इति शब्दः तस्य लोपः कृतः अनेन सूत्रेण द इति अभ्यासस्य लोपे देध इति अवशिष्टं देध अग्रे ए वर्तते वर्ण सम्मेलने देधे इति रूपं सिद्धम्। एवमेव सर्वेषु पुरुषेषु सर्वेषु वचनेषु देध इति रूपं सर्वत्र भविष्यति तत्र ते ते प्रत्ययाः योजनीयाः रूपं सिद्धं भविष्यति। द्विवचने देध आताम ते त्वे देध आते सम्मेलने देधाते बहुवचने झस्य इरेच इत्यादेशे देध इरे सम्मेलने देधिरे मध्यम पुरुषैक वचने थासः से आदेशे से इत्यस्य वलादित्वात् आर्धातुकत्वाच्च इडागमे देध ई से सकारस्य आदेश प्रत्ययो इति षत्वे देधिषे एवं मध्यम पुरुष द्विवचने देधाते बहुवचने देधिद्वे उत्तम पुरुषैक वचने इतः इकारस्य एत्वे देधे द्विवचने वहे इत्यस्य इडागमे देधिवहे बहुवचने महे इत्यस्य इडागमे देधिमहे इति रूपम्। एवं च लिटि रूपाणि भवन्ति देधे देधाते देधिरे देधिषे देधाते देधिद्वे देधे देधिवहे देधिमहे। पूर्वम् अस्य धातोः सर्वेषां लकाराणां रूपाणि वक्तव्यानि तदनन्तरम् अत्र यानि पदकृत्यानि सन्ति तेषां व्याख्यानं विधेयम्। पूर्वं रूपाणि उच्यन्ते यतोहि अन्येषु लकारेषु कापि विशेषता अतिरिक्ता नास्ति। या प्रक्रिया पूर्वम् उक्ता अन्येषां
एधादीनां धातूनां सैव प्रक्रिया वर्तते। अतः दध धातोः लुटि लकारे रूपाणि सन्ति। कानि? दधिता, दधितारौ, दधितारः, दधितासे, दधितासाथे, दधिताद्वे, दधिताहे, दधितास्वहे, दधितास्महे। एवं दृष्टि दधिष्यते, दधिष्येते, दधिष्यन्ते, दधिष्यसे, दधिष्येथे, दधिष्यद्वे, दधिष्ये, दधिष्यावहे, दधिष्यामहे। लोटी दधतां, दधेतां, दधन्तां, दधस्व, दधेथां, दधध्वं, दधै, दधावहै, दधामहै। लङि अदधत, अदधेतां, अदधन्त, अदधथा, अदधेथां, अदधध्वं, अदधे, अदधावहि, अदधामहि। विधिलिङि दधेत, दधेयातां, दधेरन्, दधेथा, दधेयाथां, दधेध्वं, दधेय, दधेवहि, दधेमहि। आशीर्लिङि दधिशिष्ट, दधिषीयास्तां, दधिषीरन्, दधिषीष्ठा, दधिषीयास्तां, दधिषीध्वं, दधिषीय, दधिषीवहि, दधिषीमहि। लुङि अदधिष्ट, अदधिषातां, अदधिषत, अदधिष्ठा, अदधिषातां, अदधिध्वं, अदधिध्वं। अदधिष्वहि, अदधिष्महि। लृङि अदधिष्यत, अदधिष्येतां, अदधिष्यन्त, अदधिष्यथा, अदधिष्येतां, अदधिष्यध्वं, अदधिष्ये, अदधिष्यावहि, अदधिष्यामहि। एवं च सर्वेषु लकारेषु रूपाणि उक्तानि। अनन्तरम् अत्र यानि पदकृत्यानि सन्ति तानि वक्तव्यानि। अतः किं दिदिवतुः। अतः एक हल मध्ये इति सूत्रे अतः इति षष्ठ्यन्तं पदम् अस्ति। तेन किं भवति? अतः स्थाने एकारादेशो भवति। सूत्रे अतः इति किमर्थम् उक्तं? तत्र उच्यते अतः इति किम् इति प्रश्नस्य उत्तरं दिदिवतुः। यदि अतः इति न स्यात् तर्हि दिव धातोः लिटि लकारे प्रथम पुरुष द्विवचने दि दिव अतुस् इत्यत्र कित् लिट् वर्तते अतुस् तस्मिन् परे यः धातुः अस्ति दिव तत्र असंयुक्तौ हलौ स्तः दकार वकारौ तयोः मध्ये यः इकारः अस्ति तस्यापि स्थाने त्वं स्यात्। तत् न मा भूत् इत्यर्थं सूत्रे अतः इति उक्तम्। असंयुक्त हल मध्यस्थस्य अकारस्यैव भवति एत्वं न तु अन्येषां स्वराणां। दिव इत्यत्र इकारः अस्ति तस्य एत्वं न भवति। अतः दिदिवतुः इत्येव रूपं सिद्धं भवति। द्वितीयं पदकृत्यम् अस्ति तपरः किं? ररासे अकारस्य भवति सत्यं, किन्तु तत्रापि तपरकरणं किमर्थं कृतम्? अतः अ इत्यस्य अग्रे त अस्ति, तपरः अस्ति अकारः। तपरत्वात् किं भवति? उच्चार्यमाण समकालस्य ग्रहणं भवति, अर्थात् ह्रस्वस्यैव अकारस्य ग्रहणं भवति। एत्वं यद् भवति तद् असंयुक्त हल मध्यस्थस्य ह्रस्वस्यैव अकारस्य न तु आकारस्य। तेन किं भवति? ररासे इत्यत्र एत्वं न भवति। रास धातोः लिटि प्रथम पुरुषैक वचने तादेशे तस्य एषादेशे रास ए, रास धातोः द्वित्वे रास रास ए, हलादिशेषे रा रास ए, अभ्यासे आकारस्य ह्रस्वे र रास ए इत्यत्र असंयुक्त हल मध्यस्थः आकारः वर्तते रेफ सकारयोः मध्ये। तस्य आकारस्य स्थाने एत्वं न भवति, यतो हि ह्रस्वस्यैव भवति तपरकरणात्। ररासे इति उत्तरम्। एकेत्यादि किम्? एक हल मध्ये इति उक्तम्। असंयुक्त हल मध्यस्थस्य अकारस्य भवति एत्वम्।
यह अकारः असंयुक्त हल मध्यस्थः नास्ति यस्मात् अकारात् पूर्वः अथवा परः संयुक्तः वर्तते व्यंजन वर्णः तस्य अकारस्य एत्वं न भवति तेन तत् सरतुः इत्यत्र न भवति एत्वं सर धातुः अस्ति तस्य धातुः लिटि प्रथम पुरुष द्विवचने इदं रूपम् अस्ति द्विवचने लिटः स्थाने अतुषादेशे तसः तसः स्थाने लिटः स्थाने तस् तसः स्थाने अतुस् सर अतुस् अतसर इत्यस्य धातुः द्वित्वे सर अतसर अतुस् हलादिशेषे त सर अतुस् अत्र अकारः अस्ति धात्ववयवः परन्तु तस्मात् पूर्वः यः हल वर्तते सः संयुक्तः वर्तते तकार शकारयोः संयोगः अस्ति अतः अयम् अकारः असंयुक्त हल मध्यस्थः नास्ति पूर्वो वा परो वा यदि संयुक्तः वर्णः अस्ति तर्हि असंयुक्तयोः हलोः मध्ये अकारः न भवति अत्र अकारात् पूर्वः संयोगः अस्ति अतः अयम् अकारः असंयुक्त हल मध्यस्थो नास्ति तस्मात् कारणात् अस्य अकारस्य इत्वं न भवति इत्वाभावे अभ्यास लोपोऽपि न भवति तर्हि तत् सरतुः इत्येव रूपं सिद्ध्यति एक इत्यादि इत्यस्य पदकृत्यं जातम् अग्रे वर्तते अनादेशादेः किम् अनादेशादेः इत्यस्य अर्थः अस्ति लृण् निमित्तादेशादिकं न भवति यदङ्गम् यस्य अंगस्य लिटं निमित्तीकृत्य आदेशादिकं न भवति तस्य भवति यत्वाभ्यास लोपः तस्य फलं किं तच्च कणतुः अत्र न भवति यत्वाभ्यास लोपः कण धातुः लिटि लकारे प्रथम पुरुष द्विवचने रूपमिदं कण धातुः लिटि लिटः स्थाने तस् तसः स्थाने अतुस् कण धातुः द्वित्वे कण कण अतुस् हलादिशेषे कण अतुस् अभ्यासे ककारस्य कुहोश्चुः इति चुत्वं चकारो भवति अयम् आदेशः अस्ति अयं वैरूप्य संपादकः आदेशः अस्ति पूर्वं ककारः आसीत् आदेशेन ककारः गतः चकारः आगतः रूपे भेदो जातः वैरूप्य संपादकः आदेशः यत्र लिटं निमित्तीकृत्य भवति तत्र इदं सूत्रं न प्रवर्तते अत्र वैरूप्य संपादकादेशस्य कारणात् यत्वाभ्यास लोपो न भवति अतः चकण अतुस् इत्येव तिष्ठति वर्ण सम्मेलने निरुक्ते विसर्गे चकणतुः इति रूपम् लिटा आदेश विशेषणात् यह स्यादेव आदेशस्तु स्यात् परन्तु यदि तस्मिन् आदेशे लिट् निमित्तं नास्ति तर्हि आदेशे सत्यपि यत्वाभ्यास लोपौ भवतः यस्मिन् आदेशे लिट् निमित्तं भवति तस्मिन् वैरूप्य संपादके आदेशे सत्येव यत्वाभ्यास लोपौ न भवतः किंतु यस्मिन् आदेशे वैरूप्य संपादके आदेशे लिट् निमित्तं नास्ति तस्मिन् आदेशे संजातेपि यत्वाभ्यास लोपौ निर्बाधौ भवतः एव यतोहि लिटि इत्यत्र निमित्त सप्तमी अस्ति इति उक्तम् अतस्य एक देशे आदेश पदार्थे अन्वयः अस्ति इति व्याख्यातम् अतः लिण् निमित्तादेशादिकं न भवति यदङ्गम् इत्यर्थः कृतः तस्मात् कारणात् यस्मिन् आदेशे वैरूप्य संपादकेऽपि आदेशे लिट् निमित्तं नास्ति तस्मिन् आदेशे सत्यपि यत्वाभ्यास लोप सूत्रं प्रवर्तते एव लिटा आदेश विशेषणात् इह इह माने पक्षमाणे प्रयोगे स्यादेव भवति एव किम यत्वाभ्यास लोपौ भवतः एव यथा नेमिथ णम धातुः अस्ति णम प्रहुवत्वे शब्दे च अस्य णम धातोः उपदेशे यः णकारः तस्य णकारस्य स्थाने नकारः आदेशो भवति णो नः इति सूत्रेण किं भवति
णकारस्य मूर्धन्यस्य स्थाने नकारः दन्त्यः आदेशो भवति। अनेन आदेशेन वैरूप्यम् अपि आगतम्, णकारः गतः नकारः आगतः, रूपभेदो जातः। णकारस्य स्थाने नकारादेशानन्तरं धातुः संजातः नम इति, तस्य नम धातोः लिटि मध्यम पुरुषैकवचने रूपमस्ति नियमिथ। अत्र एत्वाभ्यास लोपौ भवतः। नम धातोः लिटि लिटः स्थाने शिपि शिपः स्थाने थलि नम थ थलः बलादित्वात् आर्धातुकत्वात् इडागमे नम इथ नम धातुः द्वित्वे नम नम इथ हलादिशेषे न नम इथ। अत्र असंयुक्तौ हलौ वर्तेते नकारः मकारश्च, तयोः मध्ये अस्ति अकारः ह्रस्वः, तस्य अकारस्य एत्वं भवति, अभ्यासस्य न शब्दस्य लोपो भवति। तो एत्वाभ्यास लोपे कृते नेम इथ सम्मेलने नेमिथ इति रूपं सिद्ध्यति। यदि लिटा आदेशो न विशेष्येत तदा तु अत्रापि न स्यात्। अत्र यः आदेशः अस्ति नोनः इति णकारस्य स्थाने नकारः, तत्र लिट् कारणं नास्ति, लिटि परे न भवति, उपदेशे एव णकारस्य स्थाने नकारः भवति, तत्र किमपि निमित्तं नास्ति, अनैमित्तिकः अयम् आदेशः अस्ति। अतः अत्र एत्वाभ्यास लोपौ भवतः एव। एवमेव सेः शः मर्षणे धातुः वर्तते, तत्र उपदेशे श मूर्धन्यः शकारः अस्ति, तस्य शकारस्य स्थाने अत्रापि अनैमित्तिकः सकारादेशो भवति, धात्वादेः शः सः इति सूत्रेण। तत्रापि लिट् निमित्तं नास्ति, सर्वेष्वपि लकारेषु भवति अयम् आदेशः अनैमित्तिकः, तत्र किमपि निमित्तं नास्ति, उपदेशे एव भवति। शकारस्य स्थाने सकारादेशे कृते सः धातुः भवति, तस्मात् धातुः लिटि, लिटः स्थाने प्रथम पुरुषैकवचने तादेशे तस्य एषादेशे धातुर्द्वित्वे सः सः ए अभ्यासस्य हलादिशेषे स सः ए। अत्र एत्वाभ्यास लोपौ भवतः, यतो हि असंयुक्त हल मध्यस्थः अकारः अस्ति, असंयुक्तौ हलौ स्तः सकारः हकारौ, तयोः मध्ये यः ह्रस्वः अकारः, तस्य अकारस्य स्थाने एत्वं भवति, अभ्यासस्य स इत्यस्य लोपो भवति। तो एत्वाभ्यास लोपे कृते से ए सम्मेलने सेः इति रूपं सिद्ध्यति। एवं च अत्र सर्वाणि पदकृत्यानि अपि संजातानि व्याख्यातानि। अत्रैव पाठः विरामं यातु। ओम शांति शांति शांति।